ॐ श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। अथातः तस्याशीतियम् अध्यायं व्याख्यास्यामः। इति हस्माः भगवान् आत्रेयः। तस्याशिताद्यादाहारात् बलं वर्णश्च वर्धते यस्यर्तु सात्म्यं विदितं चेष्टाहारव्यपाश्रयम्। इह खलु संवत्सरं षडङ्गं ऋतुविभागेन विद्यात्। तत्र आदित्यस्य उदगयनम् आदानं च त्रीन् ऋतून् शिशिरादीन् ग्रीष्मान्तान् व्यवस्येत्। वर्षादीन् पुनर्हेमन्तान्तान् दक्षिणायनं विसर्गं च। विसर्गे पुनर्वायवो नातिरुक्षाः प्रवान्ति। इतरे पुनरादाने सोमश्चाव्याहतबलः शिशिराभिः भाभिः आपूरयन् जगत् आप्याययति शश्वत्। अतो विसर्गः सौम्यः। आदानं पुनराग्नेयम्। तावेतावर्कवायु सोमश्च कालस्वभावमार्गपरिगृहीताः कालर्तुरसदोषदेहबलनिर्वृत्ति प्रत्ययभूताः समुपदिश्यन्ते। तत्र रविः भाभिः आददानो जगतः स्नेहं वायवः तीव्ररुक्षाश्चोपशोषयन्तः शिशिरवसन्तग्रीष्मेषु यथाक्रमं रोक्षम् उत्पादयन्तो रूक्षान् रसांस् तिक्तकषायकटुकांश्चाभिवर्धयन्तो नृणां दौर्बल्यम् आवहन्ति। वर्षा शरद् हेमन्तेषु तु दक्षिणाभिमुखेऽर्के कालमार्गमेघवातवर्षा विहतप्रतापे शशिनी चाव्याहतबले माहेन्द्रसलिलप्रशान्तसन्तापे जगति। अरूक्षा रसाः प्रवर्धन्तेऽम्ललवणमधुरा यथाक्रमं तत्र बलम् उपचीयते नृणाम् इति। भवति चात्र आदावन्ते च दौर्बल्यं विसर्गादानयोर्नृणां मध्ये मध्यबलं त्वन्ते श्रेष्ठम् अग्रे च निर्दिशेत्। शीते शीतानिलस्पर्श समृद्धो बलिनां बली पक्ता भवति हेमन्ते मात्रा द्रव्यगुरुक्षमः। स यदानेन्दनं युक्तं लभते देहजं तदा रसं हिनस्त्यतो वायुः शीतः शीते प्रकुप्यति। तस्मात् तुषारसमये स्निग्धाम्ललवणान् रसान् औदकानुपमासानां मेद्यानाम् उपयोजयेत्। विलेशयानां मासानि प्रसहानां भृतानि च भक्षयेन्मदिरां सीधुं मधुचानोऽपिबेन्नरः। गोरसानिक्षु विकृतिर्वसां तैलं नवोदनं हेमन्तेभ्यस्य तस्तोऽयम् उष्णं चायुर्न हीयते। अभ्यङ्गोत्सादनं मूर्ध्नि तैलं जेन्ताकम् आतपं भजेद्भूमिगृहं चोष्णं
उष्णं गर्भगृहं तथा शीतेषु संवृतं सेव्यं यानं शयनम् आसनं प्रावाराजिनकौशेय प्रवेणीकुथकास्त्रितं गुरुष्णवासादिग्धाङ्गो गुरुणा सदा शयने प्रमदां पीनां विशालोपचितस्तनिम् आलिङ्ग्या गुरुदिग्धाङ्गीं सुप्यात् स मदमन्मथः प्रकामं च निषेवेत मैथुनं शिशिरागमे वर्जयेद् अन्नपानानि वातलानि लघूनि च प्रवातं प्रमिताहारम् उदमन्थं हिमागमे हेमन्तशिशिरौ तुल्यो शिशिरेऽल्पं विशेषणं रोक्षम् आदानजं शीतं मेघमारुतवर्षजं तस्माद्धैमन्तिकः सर्वः शिशिरे विदिरिष्यते निवातम् उष्णं त्वधिकं शिशिरे गृहमाश्रयेत् कटुतिक्तकषायाणि वातलानि लघूनि च वर्जयेत् अन्नपानानि शिशिरे शीतलानि च वसन्ते निचितः श्लेष्मा दिनकृद्भाभिरीरितः कायाग्निं बाधते रोगांस् ततः प्रकुरुते बहून् तस्माद्वसन्ते कर्माणि वमनादीनि कारयेत् गुर्वम्लस्निग्धमधुरं दिवा स्वप्नं च वर्जयेत् व्यायामोद्वर्तनं धूमं कवलग्रहमञ्जनं सुखाम्बुना शौचविधिं शीलयेत् कुसुमागमे चन्दना गुरुदिग्धाङ्गो यवगोधूमभोजनः शारभं शासमेणेयं मांसं लावकपिञ्जलं भक्षयन्निर्गदं सीधुं पिबेन्माध्वीकमेव वा वसन्तेऽनुभवेत् स्त्रीणां काननानां च यौवनं मयूखैर्जगतः स्नेहं ग्रीष्मे पेपीयते रविः स्वादुशीतं द्रवं स्निग्धम् अन्नपानं तदाहितं शीतं सशर्करं मन्थं जाङ्गलान् मृगपक्षिणः घृतं पयःससाल्यन्नं भजन् ग्रीष्मे न सीदति मद्यम् अल्पं न वा पेयम् अथवा सुबहूदकं लवणाम्लकटुष्णानि व्यायामं च विवर्जये दिवाशीतगृहे निद्रा निशि चन्द्रांशुशीतले भजेच्चन्दनदिग्धाङ्गः प्रभाते हर्म्यमस्तके व्यजने पाणिसंस्पर्शैश्चन्दनोदकशीतलै सेव्यमानो भजेत् आस्यां मुक्तामणिविभूषितः काननानि च शीतानि जलानि कुसुमानि च ग्रीष्मकाले निषेवेत मैथुनाद्विरतो नरः आदानदुर्बले देहे पक्ता भवति दुर्बलः स वर्षास्वनिलादीनां दूषणैर्बाध्यते पुनः भूबाष्पान्मेघनिस्यन्दात् पाकात् अम्लाज्जलस्य च वर्षास्वग्निबले क्षीणे कुप्यन्ति पवनादयः
तस्मात् साधारणः सर्वो विधिर्वर्षासु सस्यते उदमन्थं दिवा स्वप्नम् अवस्यायं नदीजलम् व्यायामम् आतपं चैव व्यवायं चात्र वर्जयेत् पानभोजनसंस्कारान् प्रायः क्षुद्रान्वितान् भजेत् व्यक्ताम्ललवणस्नेहं वातवर्षाकुलेहनि विशेषशीते भोक्तव्यं वर्षास्वनिलशान्तये अग्निसंरक्षणवता यवगोधूमशालयः पुराणाजाङ्गलैर्मासैर्भोज्यायुषैश्च संस्कृतैः पीबेक्षुद्रान्वितं चाल्पं माध्वीकारिष्टमम्बुवा माहेन्द्रं तप्तशीतं वा कौपं सारसमेव वा प्रघर्षोद्वर्तनस्नान गन्धमाल्यपरो भवेत् लघुशुद्धाम्बरः स्थानं भजेत् अक्लेदिवार्षिकम् वर्षाशीतोचिताङ्गानां सहसैवार्करश्मिभिः तप्तानाम् आचितं पित्तं प्रायः शरदि कुप्यते तत्रान्नपानं मधुरं लघुशीतं सतिक्तकं पित्तप्रशमनं सेव्यं मात्रया सुप्रकाङ्क्षितैः लावान् कपिञ्जलान् एणान् उरभ्राञ्छरभान् शशान् शालिंसयवगोधूमान् सेव्यान् आहुर्घनात्यये तिक्तस्य सर्पिषः पानं विरेको रक्तमोक्षणम् धाराधरात्यये कार्यम् आतपस्य च वर्जनम् वसां तैलम् अवस्यायम् औदकानूपम् आमिषम् क्षारं दधि दिवा स्वप्नं प्राग्वातं चात्र वर्जयेत् दिवा सूर्यासु सन्तप्तं निशि चन्द्रांशुशीतलं कालेन पक्वं निर्दोषम् अगस्त्येनाविशीकृतं हंसोदकमिति ख्यातं शारदं विमलं शुचि स्नानपानावगाहेषु हितम् अम्बुयथामृतं शारदानि च माल्यानि वासांसि विमलानि च शरत्काले प्रशस्यन्ते प्रदोषे चेन्दुरश्मयः इत्युक्तं ऋतुसात्म्यं यत् चेष्टाहारव्यपाश्रयम् उपशेते यदौचित्याद् ओकः सात्म्यं तदुच्यते देशानाम् आमयानां च विपरीतगुणं गुणैः सात्म्यम् इच्छन्ति सात्म्यज्ञाश्चेष्टितं चाद्यमेव च तत्र श्लोकः ऋताव्रतौ नृभिः सेव्यम् असेव्यं यच्च किञ्चन तस्याशितीये निर्दिष्टं हेतुमत्सात्म्यमेव च इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने तस्याशितीयो नाम षष्ठोऽध्यायः इति श्री धन्वन्तरि अर्पणमस्तु।